दशकं पत् वैकुण्ठवर्धितबलोऽथ भवत् प्रसादात् अम्भोजयो निरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथा तिरश्चां जातिर्मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणं विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु तेन नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवानीं तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनि मृडो भवद्देगदेशः नामानि मे कुरु पदानि च विरिञ्ज इत्यादौ रुरोध किल तेन सरुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयितावनिताश्च दत्त्वा तावन्त्यदत्त च पदानि भवत्प्रनुन्नः प्राह प्रजाविरचनाय च सादरं तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घ सम्पूर्यमान भुवनत्रय भीतचेताः मामा प्रजासृज तपश्चरमङ्गलाय इत्याचष्टतं कमलभूर्भवधीरितात्मा तस्याथ सर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवान् भवदङ्घ्रिदासः धर्मादिकानभिसृजन् अथ कर्दमं च वाणीं विधाय भिदिरङ्गज सङ्गुलोऽभूत् त्वद्बोधितैः सनकतक्षमुखैस्तनूचैः उद्बोधितश्च विररामतमो विमुञ्चन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन् निजानन गणाश्चतुराननोऽसौ पुत्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितोऽभूत् जानन् उपायमथ देहमजो विभज्य स्त्रीपुंसभावमभजन् मनुतद्वधूभ्यां ताभ्यां च मानुषकुलानि विवर्धयं त्वं गोविन्दमारुतपुराधिपरुन्धिरोगान्